गणेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः आगच्छद्भ्यो श्रियद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च ज्ञानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्तेनाभ्यः सेनानिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमस्तेभ्यश्च वो नमो नमः कुलालेभ्यश्च कुलालेभ्यश्च वो नमो नमः पुष्परागाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिगन्धाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्मणे च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो क्रस्वाय च वामनाय च नमो बृहदे च वर्षेगसे च नमो वृद्धाय च समृद्धमने च नमः शीघ्रियाय च शीघ्र्याय च नमः ऊर्म्याय च वस्वण्याय च नमः स्रोतसावरजाय च नमो मध्यमाय च अपकल्पाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च